ओम श्री दुर्गाय नमः। श्री दुर्गाष्टोत्तर शतनाम स्तोत्रम। ईश्वर उवाच। शतनाम प्रवक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ओम सती साध्वी भव प्रीता भवानी भवमोचनी आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चंडघंटा महातपः मनोबुद्धिरहंकारा चित्तरूपा चिदाचितिः सर्वमंत्रमयी सत्ता सत्यानंद स्वरूपिणी अनंता भाविनी भाव्या भव्या भव्या सदागतिः शांभवी देवमाता च चिंता रत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञ विनाशिनी अपर्णा नेकवर्णा च पाटला पाटलावती पडांबर परिधाना कलमंजरंजनी अमे विक्रमा क्रूरा सुंदरी सुरसुंदरी वनदुर्गा च मातंगी मतंग मुनिपूजिता ब्राह्मी माहेश्वरी चैंद्री कौमारी वैष्णवी तथा चामुंडा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुंभ शुंभ हननी महिषासुरमर्दिनी मधुकैटभ हंत्री च चंडमुंड विनाशिनी सर्वासुरविनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेक शस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशोरी युवती यतिः अप्रौढ़ा च प्रौढ़ा च वृद्धमाता बलपदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी या इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायां हयं हस्तिनमय च चतुर्वर्गं तथा चान्ते लभेन् मुक्तिं च शाश्वतीं। कुमारी पूजयित्वा तु ध्यात्वा देवी सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं तस्य सिद्धिर्भवेत् देवी सर्वः सुरवरैरपि राजानो दास्तां यान्ति राज्यश्यं वाप्नुयात्। गुरोचुनालकुमेन सिंदूर कर्पूर मधुत्रयेण विलिख्ययन्त्रं विधिना विधिज्ञो भवेत् सदा धार्यते पुरारिः भौमावास्या निशामग्रे चन्द्रे शतविशां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम्। ॐ श्री दुर्गाय नमः।